ॐ वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरु। सर्वेभ्यो नमो नमः। अहम डॉक्टर रामप्रसाद जांगीड़ा अद्यतन कक्षायां भवतां समेषां हार्दिकं स्वागतं व्याहरामि। अद्य वयं शास्त्री प्रथम वर्षस्य कृते निर्धारित पाठ्यक्रमानुसारं संस्कृत वाङ्मयम् इति विषयस्य प्रथम पत्रे निर्धारित पाठ्यपुस्तकं काव्यदीपिका इत्यस्य अध्ययनं करिष्यामः। काव्यदीपिकायां केषाञ्चन प्रमुखाणां छन्दसाम् अलङ्काराणां च सामान्यरूपेण विवेचनं वर्तते। अतः सर्वप्रथमं वयं छन्दशास्त्रस्य सामान्यं परिचयं ज्ञास्यामः। किं नाम छन्दशास्त्रम् इति अयं प्रश्नः भवति सर्वप्रथमम्। इति जिज्ञासायाम् उच्यते यत् वैदिकमन्त्राणाम् अथवा वैदिकऋचाम् लौकिकपद्यानां श्लोकानां वा गेयव्यवस्था यस्मिन् शास्त्रे स्यात् तत् छन्दशास्त्रम् इति उच्यते। अर्थात् यस्मिन् शास्त्रे वैदिकमन्त्राणाम् अथवा लौकिकश्लोकानां गानव्यवस्था गेयव्यवस्था स्यात् तदेव छन्दशास्त्रम्। छन्दशास्त्रम् अवगन्तुम् अवधेयाः केचन बिन्दवः सन्ति, येषाम् उपरि अद्य वयं चर्चां करिष्यामः। ते बिन्दवः एवं प्रकारेण सन्ति: छन्दसः परिभाषा, छन्दशास्त्रस्य महत्त्वं, छन्दशास्त्रस्य इतिहासः, छन्दशास्त्रस्य आचार्यपरम्परा, छन्दशास्त्रस्य प्रसिद्धाः आचार्याः, तेषां ग्रन्थाश्च, छन्दसः भेदाः, वृत्तभेदाः, लघुगुरुविचारः, मात्राविचारः, गणविचारः, अन्य पारिभाषिक शब्दाः। सर्वप्रथमं वयं छन्दसः व्युत्पत्तिजन्या परिभाषा का भवति इति विषये ज्ञास्यामः। संस्कृतभाषायां छन्दधातोः छादनार्थे आह्लादनार्थे च घञ् प्रत्ययकृते सति छन्दः इति शब्दः निष्पद्यते। छन्दस् इति शब्दस्य द्वौ अर्थौ भवतः: आच्छादनम् आह्लादनं च। अत्र यास्काचार्यः अपि निर्वचनं कुर्वन् निर्वचनदृष्ट्या छन्दसः परिभाषां करोति। छन्दांसि छादनात् येन भावरसादयः आच्छादिताः भवन्ति तच्छन्दः उच्यते। द्वितीयः अर्थः वर्तते आह्लादनम्।
आह्लादनम इत्युक्ते आनंदः। यदि आह्लादने इति धातोः छन्दयति आह्लादयति अथवा छन्द्यते अनेन इति व्युत्पत्त्या असुन प्रत्यय कृते सति छन्दस् इति शब्दस्य निष्पत्तिर्जायते। अर्थात येन सहृदय पाठकानां रसिकानां वा आह्लादः आनन्दः वा जायते तदेव छन्दः इति व्युत्पत्तिजन्या इयं परिभाषा वर्तते। महर्षि कात्यायनः अपि छन्दसः लक्षणं कुर्वन् कथयति यदक्षर परिमाणं तच्छन्दः। यत् अक्षराणां परिमाणं तच्छन्दः भवति। अर्थात यस्याम रचनायां मात्राणां अक्षराणां यतेश्च कश्चन विशेषः नियमः स्यात्, काचित् विशिष्टा व्यवस्था भवेत्, सा एव रचना छन्दः इति भवति। महर्षि कात्यायनः वदति एवम्। इतः परं वयं पश्यामः छन्दशास्त्रस्य महत्त्वम्। वयं जानीमः यत् संस्कृतवाङ्मये छन्दशास्त्रस्य विशिष्टं महत्त्वं वर्तते। भवद्भिः पठितं पूर्वम् अपि पठितम् अस्ति यत् वेदस्य 6 अङ्गेषु अपि छन्दसः गणना भवति। अस्य महत्त्वम् एव वर्तते यतोहि काव्येषु मोहकता, रमणीयता, आह्लादकता वा छन्दसा एव भवति। यावत् कालपर्यन्तं छन्दशास्त्रस्य ज्ञानं न भवति तावत् कालपर्यन्तं काव्यसु मोहकता, रमणीयता, आह्लादकता, आनन्दः वा भवितुं न शक्नोति। एवं प्रकारेण छन्दशास्त्रस्य विशिष्टं स्थानम् अस्ति एव। भगवता पाणिनिना अपि पाणिनीयशिक्षायां प्रोक्तं यत् छन्दः पादौ तु वेदस्य। छन्दः पादौ तु वेदस्य। मया इदानीं पूर्वम् एव उक्तं यत् वेदस्य षडङ्गानि सन्ति। व्याकरणं, ज्योतिष, निरुक्त, छन्द। तो तत्र 6 अङ्गेषु छन्दसः अपि गणना भवति। तस्य किं वैशिष्ट्यम्? तत्र उच्यते कि यथा मानवः पादौ विना चलितुम् असमर्थः भवति तथैव वेदपुरुषः अपि छन्दः विना चलितुम् असमर्थः। अर्थात् छन्दसां ज्ञानं विना वेदमन्त्राणां सम्यक् उच्चारणं न भवति। यः जनः, यः वेदज्ञः छन्दसां ज्ञानं न प्राप्नोति सः वेदमन्त्राणाम् अथवा लौकिकश्लोकानां सम्यक् प्रकारेण उच्चारणं कर्तुं न शक्नोति। शास्त्रेषु उक्तम् अपि अस्ति यत् यः वैदिकः छन्दसां ज्ञानं विना देवान् उपासते, अर्थात् देवानाम् उपासनां करोति, यज्ञं करोति, वेदम् अधीते, अध्यापयति च, सः पापीयान् भवति। अर्थात्
तेन वैदिकेन यानि कर्माणि कृतानि छंदसां ज्ञानं विना तो तेषां फलं न प्राप्यते। एवमेव लौकिक संस्कृत साहित्येपि विशेषतः छंदसां प्रयोगः दृश्यते भवति। अतः लौकिक साहित्यस्य वैदिक साहित्यस्य च सम्यक् उच्चारण ज्ञानाय छन्दशास्त्रस्य ज्ञानं नितान्तम् आवश्यकं वर्तते। अग्रे पश्यामः छन्दसः इतिहासः। भवन्तः जानन्ति यत् संहिता ब्राह्मणग्रन्थेषु छन्दसः उल्लेखः अस्ति। तत्र तेषु ग्रन्थेषु छन्दो नाम्नः उपलभ्यत्वात् एव प्रतीयते यत् छन्दसः उत्पत्ति वैदिक काले एव जाता आसीत्। ऋग्वेद सामवेदयोः सर्वे मन्त्राः छन्दोबद्धाः सन्ति इत्यपि वयं जानीमः। यजुर्वेदस्य गद्यात्मकाः पद्यात्मकाश्च सर्वे मन्त्राः छन्दोबद्धाः सन्ति। अस्य यद्यपि अनेकैः आचार्यैः बहूनि छन्दशास्त्राणि लिखितानि, तथापि अस्य छन्दशास्त्रस्य प्रतिनिधि ग्रन्थः छन्दसूत्रम् एव वर्तते, यस्य प्रणेता आचार्य पिङ्गलः अस्ति। अस्य ग्रन्थस्य उपरि आचार्य हलायुधेन मृतसञ्जीवनी नाम्नी टीका अपि लिखिता वर्तते। इयं टीका प्रसिद्धा टीका अस्ति। अग्रे वयं पश्यामः छन्दशास्त्रस्य आचार्य परंपरा। पिङ्गल सूत्रम् अधिकृत्य एका टीका लिखिता आसीत्। तस्याः नाम वर्तते यादव प्रकाश टीका। तस्याः अन्तिम श्लोकेन छन्दशास्त्रस्य आचार्य परंपरायाः ज्ञानं भवति। तदनुसारं छन्दशास्त्रस्य प्रथमः प्रवर्तकः भगवान् शङ्करः अस्ति। भगवतः शङ्करात् देवगुरु बृहस्पतिः इदं छन्दशास्त्रम् अधीतवान्। ततः दुश्च्यवनः इन्द्रः, ततः असुरगुरुः शुक्राचार्यः, शुक्राचार्यात् माण्डव्य ऋषिः, माण्डव्य ऋषितः यास्काचार्यः, यास्काचार्यात् पिङ्गलाचार्यः। एवं प्रकारेण छन्दशास्त्रस्य आचार्य परंपरा अस्माभिः दृश्यते। अग्रे वयं पश्यामः छन्दशास्त्रस्य प्रसिद्धाः आचार्याः
तेषां ग्रन्थाश्च मया पूर्वम् एव उक्तमासीत् यत् छन्दशास्त्रस्य बहवः आचार्याः सन्ति, तेषु केचन प्रसिद्धाः आचार्याः, तेषाम् एव नामोल्लेखः अस्माभिः मया अत्र कृतः। तैः आचार्यैः लिखिताः ग्रन्थाः अपि, तेषाम् अपि नामोल्लेखः मया अत्र कृतः। वयं सर्वेपि जानीमः यत् सम्पूर्ण संस्कृतवाङ्मये बहूनि वैदिकानि लौकिकानि च छन्दशास्त्राणि समुपलभ्यन्ते। तेषु केषाञ्चन ग्रन्थानां नामानि तेषाम् आचार्याणां नामानि एव अधः मया लिखितानि सन्ति। यथा आचार्य पिङ्गलः, तस्य ग्रन्थः अस्ति छन्दसूत्रम्। एतस्मिन् ग्रन्थे छन्द शास्त्रस्य विवेचनं वर्तते। महाकवि कालिदासः, तेषां ग्रन्थः वर्तते श्रुतबोधः। आचार्य क्षेमेन्द्रः, तेषां ग्रन्थः सुवृत्तितिलकम्। हेमचन्द्रः छन्दोनुशासनम्। आचार्य केदारभट्टः वृत्तरत्नाकरः। आचार्य जयदेवः जयदेवछन्दः। आचार्य गंगादासः, तेषां ग्रन्थः अस्ति छन्दोमञ्जरी। दामोदरमिश्रः, तेषां ग्रन्थः वाणीभूषणम्। श्रीशेखरभट्टः वृत्तमौक्तिकम्। श्रीकृष्णभट्टः वृत्तमुक्तावली। आचार्य जनाश्रयः, तेषां प्रसिद्धः ग्रन्थः वर्तते जनाश्रयी छन्दोविचिति। एतेषु सर्वेषु ग्रन्थेषु अपि छन्दशास्त्रस्य विवेचनं द्रष्टुं शक्यते। वयं पश्यामः छन्दसः भेदाः। प्रथमं वयं पश्यामः छन्दसे द्वौ भेदौ भवतः प्रामुख्येन लौकिकं वैदिकं च। वैदिकं लौकिकं च। सर्वप्रथमं वैदिक छन्दः, अर्थात वैदिक साहित्ये प्रयुज्यमानानि छन्दांसि वैदिक छन्दांसि भवन्ति। यानि छन्दांसि वैदिक वाङ्मये प्रयुज्यमानानि भवन्ति तानि वैदिक छन्दांसि। तानि एवं सन्ति, तेषां नामानि एवं प्रकारेण सन्ति यथा गायत्री 24 अक्षराणि एतस्मिन् छन्दसि अस्ति। 24 अक्षराणि एतस्मिन् छन्दसि सन्ति। उष्णिक छन्दसि 28 अक्षराणि। अनुष्टुप् छन्दसि 32। बृहति छन्दसि 36। पंक्तिः छन्दसि 40। त्रिष्टुप् छन्दसि 44। जगति छन्दसि 48 अक्षराणि भवन्ति। एतानि सप्त छन्दांसि प्रमुखतया वेदेषु प्रयुक्तानि सन्ति। अग्रे पश्यामः लौकिक छन्दः। लौकिक साहित्ये प्रयुज्यमानानि छन्दांसि लौकिक छन्दांसि भवन्ति। यथा अनुष्टुप्, उपजाति, इन्द्रवज्रादयः। इदं लौकिक छन्दः पुनरपि द्विविधं भवति, वर्णिक छन्दः, मात्रिक छन्दश्च। वर्णिक छन्दः वृत्तम्। वर्णिक छन्दसः अपरं नाम वृत्तम् अपि वर्तते।
अस्य लक्षणं वर्तते अक्षरै गणना यत्र, अर्थात यस्मिन् छन्दसि अक्षराणां गणना भवति तत् वर्णिक छन्दः कथ्यते। यस्मिन् छन्दसि अक्षराणां पादस्थ अक्षराणां, केषाम् अक्षराणां? पादस्थ चरणस्थ, यतोहि एकस्मिन् श्लोके 4 पादाः सन्ति। पादस्थ अक्षराणां गणना यस्मिन् छन्दसि भवति तत् वर्णिक छन्दः अथवा वृत्तम्। श्लोकः अपि उच्यते वृत्तम् इत्यस्य पर्यायनां श्लोकः, यथा उपेन्द्रवज्रा, इन्द्रवज्रा, वसन्ततिलकादयः। मात्रिक छन्दः। जातिः अस्य छन्दसः अपरं नाम। अस्य किम लक्षणम् इति जिज्ञासायाम् उच्यते मात्राभिर्गणना यत्र, अर्थात यस्मिन् छन्दसि पादस्थवर्णानां मात्राः गण्यन्ते तत् मात्रिक छन्दः। अत्र विशिष्टम् एवमेव एतदेव यत् श्लोकस्थ ये पादाः सन्ति, तो पादस्थ वर्णानाम् अक्षराणां नाम वा मात्राः तत्र गण्यन्ते, तदेव मात्रिक छन्दः भवति। यथा आर्या। अग्रे पश्यामः वृत्तभेदाः। पूर्वमेव मया उक्तम् आसीत् यत् वर्णिक छन्दः तदेव वृत्तम्। तस्य पुनरपि भेदाः भवन्ति। वृत्तस्य प्रामुख्येन 3 भेदाः भवन्ति। समम् अर्धसमं वृत्तं विषमं च तथा परम्। प्रथमः भेदः समवृत्तं, द्वितीयः भेदः अर्धसमवृत्तं, तृतीयः भेदः विषमवृत्तम् इति। समवृत्तस्य लक्षणं वर्तते यस्य छन्दसः 4 पादाः समानेन लक्षणेन युक्ताः भवन्ति तत् समवृत्तम्। यथा इन्द्रवज्रा, वसन्ततिलकादयः। इन्द्रवज्रा छन्दसि वयं पश्यामः। इन्द्रवज्रा छन्दसि 4 पादाः, 4 अपि पादेषु 11 अक्षराणि भवन्ति। अतः इन्द्रवज्रा छन्दः समवृत्तं छन्दः वर्तते। अर्धसमवृत्तम् अस्य छन्दसः परिभाषा भवति यस्य छन्दसः प्रथमचरणः तृतीयचरणसदृशः, द्वितीयः च चतुर्थचरणसदृशः भवति तद् अर्धसमवृत्तं। यथा वियोगिनी। अर्थात प्रथमः चरणः तृतीयः चरणः समानः भवति, द्वितीयः चरणः चतुर्थचरणः च समानः भवति, तदेव अर्धसमवृत्तम्। तृतीयः भेदः विषमवृत्तम्। यस्य छन्दसः 4 अपि चरणेषु भिन्नलक्षणता स्यात् तद् विषमं वृत्तम्। यथा उद्गाथादयः। एवं प्रकारेण वृत्तस्य प्रामुख्येन 3 भेदाः अस्माभिः अवलोकिताः। अग्रे पश्यामः यत् छन्दशास्त्रे लघुः गुरु अक्षराणाम् अपि महत्वपूर्णं स्थानं वर्तते। लघुमात्रा गुरुमात्रा का भवति
इति विषये चर्चां वयं कुर्मः। यतो हि छन्दसां ज्ञानाय लघुगुरु अक्षराणां ज्ञानम् आवश्यकं भवति। तथा हि लघुवर्णः कः भवति अयं प्रश्नः भवति। तर्हि उच्यते एकमात्रिकः भवति लघुवर्णः। ह्रस्वस्वरः लघु भवति, यथा ए, ई, उ, रि, लि। एते पञ्चस्वराः सन्ति। सर्वेपि एते पञ्चस्वराः ह्रस्वस्वराः। ह्रस्वस्वरयुक्तः व्यञ्जनोऽपि लघुः भवति, यथा क, धन, अ इति ह्रस्वस्वरः, क इति व्यञ्जनवर्णः। संयोगे क इति वर्णः ह्रस्ववर्णः, लघुवर्णः। च, ट, त, प इत्यादयः। द्वितीयः अस्ति गुरुवर्णः। गुरुवर्णः कः भवति इति प्रश्नः। तर्हि उच्यते द्विमात्रिकं भवति गुरुवर्णः। दीर्घस्वरस्य गुरुसंज्ञा भवति, यथा आ, ई, उ, रि, ए, ऐ, ओ, औ। दीर्घस्वरयुक्तः व्यञ्जनोऽपि गुरुः भवति, यथा का, क, धन, आ। क इति व्यञ्जनवर्णः, आ इति दीर्घस्वरः, मिलित्वा का। एवमेव चा, टा, ता, पा इत्यादयः। अनुस्वार सहितः वर्णोऽपि गुरु भवति, यथा कम। क वर्णः उपरि क वर्णः वर्तते, उपरि अनुस्वारः। कम, चम, टम, तम, पम इत्यादयः। विसर्गान्तः वर्गोऽपि गुरुः भवति, यथा कः, चः, टः, तः, पः इत्यादयः। संयुक्ताक्षरात् पूर्ववर्णः गुरु भवति। प्रथमः वर्णः एकस्मिन् शब्दे, यथा प्रथमः वर्णः लघुः, अग्रिमः परवर्ती वर्णः संयुक्त अक्षरः, यथा यक्षः। अत्र क, क्ष, अ। श मिलित्वा क्ष इति भवति, संयुक्त अक्षरः अयम्। अतः इतः पूर्वं यकारः गुरुः भवति। लक्षणे उक्तं संयुक्ताक्षरात् पूर्ववर्णः गुरुः भवति। अतः यक्षः इति शब्दे क्षक्षः संयुक्ताक्षरः वर्तते, यकारः गुरुः। यद्यपि लघु दृश्यते, तथापि संयुक्ताक्षरात् गुरु संज्ञा भवति। चरणस्य अन्तिमम् अक्षरं विकल्पेन लघु अथवा गुरु भवति। पादान्तम्, श्लोकस्य पादान्तम् अक्षरं विकल्पेन लघुः अथवा गुरुः भवति। आवश्यकतानुसारं कर्तुं शक्यते। लघोः चिह्नं सरलरेखा सदृशं भवति, गुरोः चिह्नम् अवगरः सदृशं भवति। एवं प्रकारेण छन्दशास्त्रे लघुगुरुविचारः अस्माभिः अवलोकितः। अग्रे वयं पश्यामः मात्राविचारः।
भवन्तः सर्वेपि जानन्ति यत् मात्रा का भवति। तर्हि उच्यते अक्षराणाम् उच्चारणकाले यः समयः लगति सा मात्रा इति उच्यते। अक्षराणां वर्णानां वा उच्चारणकाले यः कालः लगति समयः लगति सा एव मात्रा इति उच्यते। यथा अ, इ, उ, रि, लृ एते रसस्वराः सन्ति। एभिः स्वरैः सहितानि ह्रस्वाक्षराणि एकमात्रा युतानि भवन्ति। एवमेव आ, इ, उ, रि एते दीर्घस्वराः सन्ति। दीर्घस्वरैः सहितानि अक्षराणि द्विमात्रायुतानि भवन्ति। तर्हि छन्दसां ज्ञानाय मात्रा ज्ञानम् अपि आवश्यकं भवति। छन्दज्ञानाय गणविचारः अपि आवश्यकः भवति। तर्हि कः भवति गणः? का च अस्य गणस्य परिभाषा? तर्हि उच्यते त्रयाणां वर्णानां समूहो गण इति उच्यते। त्रयाणाम् अक्षराणां समूह। छन्दशास्त्रे अष्टसंख्याकाः गणाः भवन्ति। तथा च एकः लघुवर्णः एकः गुरुवर्णः च भवति। तेषां गणानां स्वरूपं परिज्ञानाय ये माता राजभानसलगाः इति सूत्रं विद्यते। पूर्वकक्षासु भवद्भिः पठितम् एव इदं सूत्रं ये माता राजभानसलगाः सूत्रमिदं भवद्भिः मन्ये पठितं पूर्वं स्यात्। इदं गणबोधक सूत्रं वर्तते। अर्थात गणानां ज्ञानम् एतेन सूत्रेण भवति। सूत्रानुसारं गणानां ह्रस्व दीर्घ स्वरूप विचारः कर्तुं शक्यते। यस्य गणस्य स्वरूप जिज्ञासा भवति तर्हि ततः प्रारभ्ये परवर्ती वर्णद्वयं स्वीकृत्य तद्गणस्य स्वरूपं ज्ञातुं शक्यते। यथा यगणस्य कृते ये माता इति वर्णत्रयं स्वीक्रियते। यगणस्य स्वरूपं वर्तते सरलरेखा अवग्रह पुनः अवग्रह। एवं प्रकारेण गणानां ज्ञानं भवति। अग्रे वयं पश्यामः गणसूचकचक्रे गणनामानि वर्णाः वर्णानां मात्राः। तर्हि पश्यामः यगणः यकारात् प्रारम्भं कृत्वा परवर्ती वर्णद्वयं ये माता यगणः इत्यस्य स्वरूपम् अस्ति ये माता। अत्र द्रष्टुं शक्यते ये माता। मात्राः एवं प्रकारेण सन्ति। लघुमात्रा दीर्घमात्रा गुरुमात्रा। लघु गुरु गुरु। एवमेव मगण मगणः। तर्हि मातारा गुरु गुरु गुरुमात्रा। तगणः तगणः। ताराज ताराज गुरु
गुरुः लघुः। रगणः राजभा राजभा। रा गुरुः लघुः गुरुः। जगणः जभान लघुः गुरुः लघुः। भा भगण भानस गुरुः लघुः लघुः। नगण नगण नगण। नसल लघु लघु लघु। सगण सलगा लघु लघु गुरुः। लघु मात्रा लघु। गाह गुरु गुरुः मात्रा गुरुः मात्रा अवग्रह। तो एवं प्रकारेण गणसूचक चक्रे वयं गणानां नामानि अपि द्रष्टुं शक्नुमः, वर्णाः अपि द्रष्टुं शक्नुमः, तेषां वर्णानां मात्राणां स्वरूपमपि द्रष्टुं शक्नुमः। अन्ते वयं पश्यामः अन्ये केचन पारिभाषिक शब्दाः अपि सन्ति येषां छन्दशास्त्रे महत्वपूर्णं योगदानं भवति। यथा पादलक्षणं ज्ञेयः पादचतुर्थोऽंशः अर्थात छन्दसः चतुर्थः भागः पादः भवति। यतिलक्षणं यतिर्विच्छेद संज्ञिका। यतेः लक्षणं वर्तते यति विच्छेद संज्ञिका अर्थात छन्दसः पठन काले उच्चारण काले स्थाने स्थाने यः विरामः भवति विरामः तस्य यति संज्ञा भवति। एवमेव युक् अयुक् संज्ञे युक् समम विषमम चायुक् स्थानं सद्भिर्निगद्यते। अर्थात छन्दशास्त्रे द्वितीय चतुर्थादि स्थानं सम। छन्दशास्त्रे पादस्थ द्वितीय चतुर्थादि द्वितीयः पादः चतुर्थपादः सम इति पदेन व्यवह्रियते। युक् इति नाम्ना अपि उच्यते। प्रथमः तृतीयादि स्थानं च विषमम् अथवा अयुक् इति कथ्यते। एवं प्रकारेण अद्य अस्माभिः छन्दशास्त्रस्य सामान्य परिचयः अस्माभिः दृष्टः ज्ञातः। वयम् अद्य केवलं छन्दशास्त्रस्य सामान्यं परिचयं ज्ञातवन्तः। आगामी भागे छन्दसां लक्षणं तेषाम् उदाहरणं किं लक्षणं किम् उदाहरणं भवति इति विषये अग्रे वयम् अध्ययनं करिष्यामः। भवद्भिः ध्यानपूर्वकं श्रुतम् अतः सर्वेषां धन्यवादः। पुनः मिलामः।